इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः गणेश हेगडे। आदौ मुख्यवार्ताः। प्रधानमन्त्री श्री नरेन्द्र मोदी 47-उत्तर-2000 विकसित भारतस्य लक्ष्यपूर्त्यर्थं युवाभ्यः विचारसंग्रहार्थं श्वः एकस्य अभियानस्य आरम्भं करिष्यति। पूर्व केन्द्रीय मन्त्री श्री विष्णुदेव साई छत्तीसगढ़स्य अग्रिमं मुख्यमन्त्रिरूपेण भविष्यति। इंडोनेशिया देशस्य पर्यटन मन्त्रालयेन भारतेन सह 20 देशेभ्यः यात्रिकाणां निःशुल्क प्रवेश वीजा प्रदानस्य प्रस्तावः कृतः अस्ति। प्रथम खेलो इंडिया प्यारा क्रीडा प्रतिस्पर्धाः अद्यारभ्य नवदिल्ल्यां समारब्धाः। अपि च क्रिकेट प्रतिस्पर्धायां भारत दक्षिण आफ्रिका दले अद्य डर्बन इत्यत्र स्वकीयायां प्रथमायां 20-20 अन्ताराष्ट्रिय क्रिकेट प्रतिस्पर्धायां परस्परं सम्मुखीकरिष्यतः। अथ वार्ताः विस्तरेण। प्रधानमन्त्री श्री नरेन्द्र मोदी 47-उत्तर-2000 विकसित भारतस्य लक्ष्यपूर्त्यर्थं युवाभ्यः विचारसंग्रहार्थं श्वः एकस्य अभियानस्य आरम्भं करिष्यति। नीति आयोगस्य मुख्य कार्याधिकारी बी.वी. राव सुब्रह्मण्यम अद्य नवदिल्ल्याम् उक्तवान् यत् अस्मिन् कार्यक्रमे प्रायः 700 विश्वविद्यालयानां कुलपतिनः संस्थानानां प्रमुखाः च उपस्थिताः भविष्यन्ति। सः उक्तवान् यत् प्रत्येकस्मिन् राजभवने विकसित भारत विषये एकदिवसीया कार्यशाला आयोजिता भविष्यति। श्री सुब्रह्मण्यम उक्तवान् यत् देशस्य छात्राः विकसित भारतस्य बृहत्तमाः वाहकाः भविष्यन्ति। सः उक्तवान् यत् छात्राणां विचाराः विकसित भारतस्य दृष्टौ समाविष्टाः भविष्यन्ति। पूर्व केन्द्रीय मन्त्री श्री विष्णुदेव साई छत्तीसगढ़स्य अग्रिम मुख्यमन्त्री भविष्यति। अद्य रायपुरे केन्द्रीय पर्यवेक्षकाणां अर्जुन मुंडा, सर्बानंद सोनोवाल, दुष्यंत कुमार गौतमानां समक्षं भाजपा दलस्य नवनिर्वाचितानां 54 विधायकानां संगोष्ठ्यां श्री विष्णुदेवः विधायक दलस्य नेतृरूपेण चितः। छत्तीसगढ़स्य भाजपा दलस्य पूर्वाध्यक्षः श्री विष्णुदेवः राज्यस्य कुनकुरी विधानसभा स्थानात् विजयी अस्ति। भाजपा दलेन राज्यस्य 90 स्थानेषु 54 स्थानानि विजितानि। श्री विष्णुदेवः छत्तीसगढ़स्य जनप्रिय आदिवासी नेता वर्तते। इतः पूर्वं सः केन्द्रीय राज्य मन्त्रिरूपेण इस्पात खनिज श्रम उद्योग संभागेषु कार्यं कृतवान् अस्ति। पर्यटकानां भ्रमणं वर्धयितुम् अर्थव्यवस्थायाः विषये गुणकप्रभावम् आनेतुम् इंडोनेशिया देशस्य पर्यटन मन्त्रालयेन भारतेन सह 20 देशेभ्यः यात्रिकाणां निःशुल्क प्रवेश वीसा प्रदानस्य प्रस्तावः कृतः अस्ति। पर्यटन रचनात्मक अर्थव्यवस्थायाः मन्त्री सैंडियागा सलालुद्दीन ऊनो वर्यः जकार्ता नगरे अवदत् यत् साम्प्रतान् वीसा मुक्तदेशान् विहाय 20 अन्यदेशाः वीसा मुक्त्यर्थं प्रस्ताविताः, येषु विदेशीय पर्यटकानां संख्या अधिका अस्ति। सः अवदत् यत् 20 देशेभ्यः निःशुल्क प्रवेश वीसानां प्रावधानेन विदेशीय पर्यटकानां आगमनस्य वृद्धिः भविष्यति, येन वैश्विक उपभोगः वर्धते, निवेशः वर्धिष्यते, डिजिटल अर्थव्यवस्थायाः विकासाय च समर्थनं भविष्यति। संस्कृत वार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ न्यूस् ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। उपराष्ट्रपतिना जगदीप धनखडेन निगदितं यत् मानवाधिकाराणां प्रसाराय, सशक्तीकरणाय च राष्ट्रे आधारभूत संरचनायाः समग्र विकासः अत्यावश्यको वर्तते। अद्य नवदिल्ल्यां भारतमण्डपम् इत्यत्र मानवाधिकार दिवस अवसरे असौ प्रावोचत् यत् मानवाधिकारस्य प्रगतिः तस्मिन्नेव समाजे भवति यत्र सर्वेषां कृते विधिः न्यायश्च समानमेव भवेताम्। श्री धनखडः प्रोदीरितवान् यत् कोऽपि जनः विधेः समतुल्यः नास्ति। प्रवर्तमान व्यवस्थायां विधिः एव सर्वदा सर्वोपरि अस्ति इति। अत्रावसरे राष्ट्रीय मानवाधिकार आयोगस्य अध्यक्षः सेवानिवृत्तः न्यायाधीशः अरुणकुमार मिश्रः कथितवान् यत् अशेषे विश्वे आतंकवाद कारणात्
नागरिकाणां मानवाधिकाराणां गहनतया हननं जातम्। अस्मिन् अवसरे मानवाधिकाराणां सार्वत्रिक घोषणायाः 75तमः वार्षिकोत्सवः अपि समाचरितः। गृहमन्त्री अमित शाहः अद्य पटनानगरे 26तमस्य पूर्वी क्षेत्रीय परिषदः उपवेशनस्य अध्यक्षतां करिष्यति। उपवेशनेऽस्मिन् बिहार, झारखण्ड, पश्चिम बंगाल, ओडिशा राज्याणां मुख्यमन्त्रिणः सम्मिलिताः भविष्यन्ति। एतादृशम् उपवेशनं द्विपक्षीय, नानापक्षीय, क्षेत्रीय विषयाणां वार्तामाध्यमेन समाधानाय महत्वपूर्णं मञ्चं प्रददाति। एतादृशेषु उपवेशनेषु संसाधन वितरण, ऋण सहभागित्व, राज्य विवाद व्यवस्थासु चर्चा क्रियते। अद्य अस्मिन् उपवेशने राष्ट्रिय महत्वस्य विषयेष्वपि चर्चा समनुष्ठास्यते, यस्मिन् राज्याणां मुख्यसचिवाः, वरिष्ठाधिकारिणः उपस्थिताः भविष्यन्ति। रक्षामन्त्री श्री राजनाथ सिंहः अद्य नवदिल्ल्यां राजघाटस्य समीपे महात्मा गान्धिनः प्रतिमायाः अनावरणं कृतवान्। अस्मिन् अवसरे सः उक्तवान् यत् महात्मा गान्धिनः भव्य प्रतिमायाः अनावरणं प्रशंसनीय कार्यमस्ति। तेन उक्तं यत् गान्धिनः विचाराः अद्यापि प्रासंगिकाः एव सन्ति। श्री सिंहेन उक्तं यत् अहिंसायाः मार्गम् आत्मसात् कृत्य गान्धीवर्यः न केवलं भारतीयानाम् अपितु सम्पूर्ण विश्वस्य जनानां हृदये स्थानं प्राप्तवान्। श्री सिंहेन इदमपि उक्तं यत् प्रधानमन्त्री श्री नरेन्द्र मोदिना महात्मा गान्धिनः विचारधाराः आत्मसात् कृताः, अथ च जनतायाः सेवा अपि कृता अस्ति। जम्मू कश्मीरस्य उपराज्यपालेन मनोज सिन्हा इत्यनेन कथितं यत् संस्कृतम् अस्माकं मूल्यरहितं सांस्कृतिक न्यासं वर्तते, यत् सम्पूर्णे विश्वे प्रशंसनीय योग्यमपि भवति। उपराज्यपालेन संस्कृतस्य ज्ञानप्रणालीं संवर्धयितुं सर्वैः हितधारकैः आग्रहः विहितः। तेन उक्तं यत् अस्यां भाषायां विज्ञान, चिकित्सा, वनस्पति विज्ञान, साहित्य इत्येतान् समेत्य सर्वाणि ज्ञानानि समाविष्टानि विद्यन्ते। असौ अभिव्यक्तवान् यत् जम्मू कश्मीरस्य विश्वविद्यालयेषु हिंदी, संस्कृत, भारतीय दर्शनानां सर्वाणि पदानि सम्पूरितानि। सम्प्रति केन्द्रशासित प्रदेशेऽस्मिन् अस्य विश्वविद्यालयश्च भारतीय दर्शनस्य अध्यापनं प्रचलति। उपराज्यपालः अद्य श्री कैलाख ज्योतिष वैदिक संस्थान ट्रस्ट इत्येतस्य 11 स्थापना दिवस समारोहं सम्बोधयन् आसीत्। प्रथमा खेलो इंडिया प्यारा क्रीडा स्पर्धाः अद्यारभ्य नवदिल्ल्यां समारब्धाः। 8 दिवसानाम् अस्मिन् क्रीडायोजने सर्विसेस् स्पोर्ट्स् कंट्रोल बोर्ड इत्येतं समेत्य 32 राज्यानां केन्द्रशासित प्रदेशानां च 14 शताधिकाः क्रीडकाः भागं भजन्ति। एतस्यां प्यारा प्रतिस्पर्धायां धावन, धनुर्विद्या, पादकन्दुक, भारोत्तोलन सदृश्यः 7 प्रतिस्पर्धासु क्रीडकाः स्पर्धयिष्यन्ते। खेलो इंडिया प्यारा गेम्स इत्यस्याः प्रतिस्पर्धायाः मुख्य उद्देश्यं वर्तते यत् दिव्यांग क्रीडकेभ्यः स्वीय कौशल प्रदर्शनाय, विकासाय च अवसर प्रदानम्। युव कार्य क्रीडा मंत्रालयः अवोचत् यत् एतेभ्यः क्रीडकेभ्यः व्यापक स्वास्थ्य प्रबन्धः अपि विहितः वर्तते। अंतर्राष्ट्रीय महिला 20x20 क्रिकेट प्रतिस्पर्धा श्रृंखलायाः द्वितीयायां प्रतिस्पर्धायां ह्यः रात्रौ मुम्बय्याः वानखेड़े क्रिकेट क्रीडाङ्गणे इंग्लैंड दलेन भारतदलं 4 क्रीडकैः पराजितम्। एतेन सह इंग्लैंड दलं 2-0 इत्यङ्क अन्तरालेन अग्रे प्रचलति। क्रिकेट प्रतिस्पर्धायां भारत दक्षिण आफ्रिका दले अद्य डर्बन इत्यत्र स्वकीयायां प्रथमायां 20x20 अंतर्राष्ट्रीय क्रिकेट प्रतिस्पर्धायां परस्परं सम्मुखीकरिष्यतः। प्रतिस्पर्धायाः प्रसारणं सायं 7:30 भविष्यति। सूर्यकुमार यादवः दल नायकत्वेन भारतीय दल नेतृत्वं करिष्यति। पुनः मुख्यवार्ताः एकवारम्। प्रधानमंत्री श्री नरेन्द्र मोदी 47-द्विसहस्रतम वर्षाभ्यन्तरे विकसित भारतस्य लक्ष्यपूर्त्यर्थं युवाभ्यः विचारसंग्रहार्थं श्वः एकस्य अभियानस्य आरम्भं करिष्यति। पूर्व केन्द्रीय मंत्री श्री विष्णुदेव साई छत्तीसगढ़स्य अग्रिम मुख्यमंत्री भविष्यति इति वार्ताः।